त्र्यम्बकं यजामहे सुगन्धिं पुष्पवासनं स्वाहा। ओम ଦାଦା ଘିଅ ଅଛି କି? ଦାଦା ଘିଅ ଘିଅ। भर्गो देवसतिमहि स्वाहा गायत्री नमः। ଗୁଆ ଘିଅ ଯୋଉ ଘିଅ ହେଲେ ବି ଚଳିବ। ଦେଇଦେ। ଏଇଟା ନୁହଁ, ଏଇଟା ରୋଷେଇ ହବ। ସବୁ ଯୋଉ କ୍ଷୀର ପାଇଁ ओम भूर्भुवः तस्य वितर्वणं भर्गो देवसतिमहि ध्येयमपतत् स्वाहा गायत्री नमः। ओम भूर्भुवः तस्य वितर्वणं भर्गो देवसतिमहि ध्येयमपतत् स्वाहा गायत्री नमः। ओम भूर्भुवः तस्य वितर्वणं भर्गो देवसतिमहि ध्येयमपतत् स्वाहा गायत्री नमः। ओम भूर्भुवः तस्य वितर्वणं भर्गो।